श्रीवाराहीसहस्रनामम् ओम् ऐन्द्रौ वाराह्यै नमः ओम् ऐन्द्रौ वामन्यै नमः ओम् ऐङ्ग्लौ वामायै नमः ओम् ऐन्द्रौम् बगडायै नमः ॐलौ मासव्यै नमः ओम् ऐन्द्रौम् बसवे नमः वोमैन्द्वौ वैदेह्यै नमः वोमैन्द्वौ निरसुवे नमः वो मैन्द्वौ बालाय इमः वो मैन्द्वौ वरदाय इमः वोमैन्प्लौ विष्णुवल्लभाय इमः वो नमः वन्दिताय इमः वसुधायै नमः इमः वोमैप्लौ अस्याय इमः वोमयिङ्ग्लौ व्यात्तास्याय इमः वोमयिङ्ग्लौ वञ्चिन्यै नमः वोमैङ्ग्लौ बलाय नमः वोमै द्लौ वसुन्धराय इमः वोमैम्ब्लौ वीथिहोत्राय इमः वोमै द््लौ वीथिराजाय इमः वोमैङ्ग्लौ विहायस्य इ नमः वो वोमैङ्ग्लौम् दर्वाय नमः वो खनिप्रियायै नमः वो वोमैङ्ग्लौम् काम्यायै नमः वो मैन्ग्लौ तमलाय नमः वो मैन्ग्लौम् काञ्चन्यै नमः वो वोमैङ्ग्लौम् रमाय नमः वोमैन्ग्लौ धूम्राय इमः वोमैन्ग्लौ कपालिन्यै नमः वोमैङ्ग्लौ वामाय इमः वोमैन्ग्लौ कुरुकुल्लाय इमः वोमैङ्ग्लौ कलावत्यै नमः वोमैङ्ग्लौ याम्याय इमः वोमै द्लौ आग्नेय इमः वोमैङ्ग्लौ धराय इमः वो वोमैङ्ग्लौम् धन्यायै नमः वो दायिन्यै नमः वो वोमैन्ग्लौम् ध्यानिन्यै नमः वो ध्रुवायै नमः वो वोमैङ्ग्लौम् धृत्यै नमः वो वोमैङ्ग्लौम् लक्ष्म्यै नमः वो जयायै नमः वो वोमैग्लौम् तुष्ट्यै नमः वो वोमैङ्ग्लौम् शक्त्यै नमः ओ मैग्लौ मेधाय नमः वो मैन्ग्लौ तपस्विन्य इ नमः वोमै ्लौम् मेधाय इमः नमः जयाय इमः वोमैग्लौ कृत्यै नमः ओमैङ्ग्लौ